ततश्च वृन्दावनतोऽतिदूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गना कदम्बकानुग्रहणा ग्रहं वहन् ततो निरीक्ष्य शरणे वनान्तरे किशोरलोकं क्षुधितं तृषाकुलम् अधोरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोदिदिव्याचनाय तान् गतेष्वथोतेष्वभिधाय तेऽभिधां कुमारकेष्वोदनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ता खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदयध्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुला इमाः इति स्मितार्द्रं भवते रितागताः ते दारकादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तोर्णमाययोः विलोलपिञ्चं चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः तदा च काचित्त्वदुपागमोद्यता गृहीतहस्तादयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोज्याननुगृह्यताः पुनः त्वदङ्गसङ्गस्पृहयोजतिर्गृहम् विलोक्य यज्ञाय विसर्जयन्निमाः चकर्थभर्तॄन् पिता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभीष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मे गदान् श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।